सा सा यदि लभ्यते क्वचित् कविता सवितेव शातनी घनमोहान्धचयस्य चिन्मयी। कविता सवितेव शातनी घनमोहान्धचयस्य चिन्मयी। भवतापविनाशनोद्धुरा मधुरासौ नवचंद्रिका स्वयं इति स्वकीय व्याहारानुगुणमद्य इतः पूर्वं सप्तकविधुरीणानां मधुमयीं काव्यमाधुरीमास्वाद्य अमन्दानन्दमन्विन्दम्। सुधियः सर्वेपि कवयः स्वस्वकाव्यनिर्माणे उत्कर्षं समाप्नुवन्तः अद्य अस्माकं चित्तम् आवर्जयन्ति। अद्यत्वे महानयं प्रसंगः यत् सुरसरस्वत्यापि प्रतिभाजुषो विद्वांसः कवयश्च तत्र तत्र सर्वकारेण सत्क्रियन्ते तेषु तेषु अवसरविशेषेषु। संस्कृतस्य काव्यवैभवं सुतरामुत्कर्षं समर्श्नुवानं प्राक्तनैः सह युवजनेषु अपि दरीदृश्यते। अद्यतनेपि कविसमवायेऽस्मिन् चरितार्थतामवाप्नोति मामकीना वाग्यम्। श्रीमद्भिः संचालकवर्यैः अनुरुद्धोऽस्मि यत् साम्प्रतिके युगे संस्कृतकाव्यं कीदृशं प्रवर्तते, तस्य का दिशा भवति एतस्मिन् विषयेपि किमपि कथयित्वा इतोऽनन्तरं काव्यपाठं करणीयम्। अत्र मन्ये मम आचार्याः गुरवः आचार्य रहस्यविहारी त्रिपाठी महाभागाः वर्तन्ते। तेषां मयि बहु स्नेहः वर्तते। अन्येपि ये ज्येष्ठाः श्रेष्ठाः वरिष्ठाः गरिष्ठाः वर्तन्ते, तेभ्योऽपि नमस्कारान् विधाय अहं किञ्चित् वच्मि। यथा अस्माभिः अस्मिन् काव्य समवाये अस्मिन् काव्य सम्मेलने श्रुतं, तत्र प्राचीना परंपरा तु संस्कृते जीवति तरां। यथा अस्माभिः अस्मन्मित्रवर्यैः तत्र रामकृष्ण पेजेन्ताय महोदयैः याः कविताः श्राविताः, चित्रकाव्यमपि तत्र श्रावितं। कवितायाः पारंपरिकं यत् स्वरूपं तत् तैः प्रदर्शितं। तथापि कविता इदानीन्तने युगे बहुषु मार्गेषु भ्रममाणा तत्र मूलं न त्यजति इति अस्मत्सुखाय वर्तते। आदौ शशिकान्ततिवारिणा शशिधरेण तत्र वाग्देव्याः वन्दनं कृतं, गुरुवन्दनं कृतं। तत्र माधुर्यमासीत् अत्यन्तम् इति सर्वैरनुभूतमेव। शशिकान्तमहाभागः अस्मद्वैदिकदर्शनविभागस्य पूर्वच्छात्रः, इदानीम् अध्यापकत्वं लभमानो वर्तते। सद्यो जातः कविरयं, तस्य कवितां श्रुत्वा अहं नितरां मोमुदीमि। एतदनन्तरं हरिद्वारतः समागतेन तु कविना वेदव्रतवर्येण देशभक्तिपरा काचन कविता श्राविता, तामपि आस्वाद्य अहं प्रसीदामि। एतदनन्तरं श्रुतमस्माभिः पण्डितवर्यस्य प्रौढरचना प्रवीणस्य डॉक्टर परमानंद झा महोदयस्य काव्यं, यत्र साम्प्रतिकी चेतना वरीवर्ति। साम्प्रतं यद् भारते विश्वस्मिन् च भवति, विश्वस्मिन् विश्वे भारते च याः घटना भवन्ति, तां व्यञ्जनया अभिधया क्वचित् लक्षणया च अभिलक्ष्य श्रीमद्भिः झा महोदयेन स्वकाव्यं रचितं। तत्र काव्ये नितरामासीत् माधुर्यम् अथ च शब्दसौष्ठवमप्यासीत् इति मया श्रुतम्। एतदनन्तरं
एतदनन्तरं लक्ष्मणपुरादागता अत्र भवति सम्मान्या रेखा शुक्ला महाभागा स्वकीयां कजरी कवितां कजरी भावितां कवितां श्रावितवती। सापि रम्या आसीत्। अन्ये ये कवयः सन्ति। अन्ते च मन्ये अहं मध्ये तत्र किञ्चित् कार्यवशात् अत्र विच्छिन्ना। तर्हि डॉक्टर लोकेशस्य काव्यं जातं न वा इति अहं न जानामि। नैवागता आगता किं? तेषामपि काव्यं मधुरमेव भवति इति अहम् अनुमिनोमि। इतोऽनन्तरं रामटेकता समायातेन अस्माकं मित्रवर्येण साहित्य अकादेमी पुरस्कार विजेतृणा डॉक्टर मधुसूदन पेन्ना महोदयेन चित्राम् आवर्जकं हृदि तावत् यस्य हृदये भावना जागर्ति यस्य श्रवणेन तादृशं काव्यं श्रावितं। तत्र बालस्य कस्यचन बालस्य तत्र काव्यथा अनुभूता कविना सा श्राविता। अद्यत्वे काव्यधाराः भिन्न भिन्न दिशासु चलति प्रवर्तते इति मया पूर्वमुक्तं। मयापि दण्डकछन्दांसि रचितानि। तत्र हिंदी भाषायां प्रयुक्तानि ये छन्दांसि यानि छन्दांसि तेषामपि रचना कृता। अथ च साम्प्रतिके युगेऽस्मिन् अस्माकं मित्रवर्यं गुर्जर निवासी अस्माकं सुहृद्वर्यः वर्तते। स हाइकु कवितां लिखति। तत्र जापानदेशीय छन्दोवृत्तिरियं ताम् अनुसृत्यापि बहवः कवयः लिखन्ति। गलज्जलिका इति नाम्ना गजल इत्यपि तर्हि पारसीककवितायाः अपि प्रवर्तनं संस्कृते कुशलतया क्रियते। गीतानि अपि लिख्यन्ते, लोकगीतान्यपि लिख्यन्ते। इदम् अत्र अवधेयं भवति। सर्वं भवतु किन्तु छन्दोवितानं विघ्नितं मा स्यात्। अथ च च्युतसंस्कृतिदोषः बहुषु काव्येषु समायाति भ्रमतया विभ्रमतया वा। गानं शोभनं स्यात् इति कृत्वा च्युतसंस्कृतिः आयाति। प्रमादेनापि च्युतसंस्कृतिः दोषः आयाति। इमे दोषाः परिहार्याः भवन्ति। अन्यथा सा कविता चिरंतना न भविष्यति। सा कविता महिषी न भविष्यति। व्याकरणादि दोषरहिता संस्कारेण संस्कृतैव कविता संस्कृत कविता इत्यहं मन्ये। अथ च अहं स्वकीयं काव्यं पठामि। प्रथमं मया सर्वलघुवर्णात्मिका एका चतुष्पदी श्राव्यते। भगवन्तं विष्णुम् उद्दिश्य श्री विष्णुनुतिः सर्वलघुवर्णात्मिका चतुष्पदी। अत्र यथा निवेदितं वर्तते एकमप्यक्षरं दीर्घं नास्ति। एकोऽपि वर्णः नास्ति दीर्घः। श्रूयतां तावत्। त्रिभुवन कमन शमन जगदघ दव दहन गहन जनि मृतिवन विदलन। त्रिभुवन कमन शमन जगदघ दव दहन। त्रिभुवन कमन शमन जगदघ दव दहन गहन जनि मृतिवन विदलन। स्वजन जन चयन नलिन नयन निधि शयन च विधि समुदयन सुख कलन। सर्वाण्यपि संबोधन पदानि। श्रुति सकल सदन मदन मद कदन विमल विधुवदन कृत दृगति वलन।
जय जय करुण हृदय भव भयमपनय नय निपुण कुमति श्रुति विचलन। जय जय करुण हृदय भव भयमपनय नय निपुण कुमति श्रुति विचलन। स्मित मधुर वचन मृदुपद विरचन गरुड गमन दनुज दमन नवघन। अशरण शरण निखिल निधि वितरण कलि कलुष हरण धृत धवल वसन। वितर चरण रति म विनयम पहर वितर चरण रति म विनयम पहर। विभुवर शुभद निरय रस निरय रय निरसन वितर चरण रति म विनयम पहर। विभुवर शुभद निरय रय निरसन। द्रुहिण गिरीश सुरपति परिगणित ललित गुणगण। द्रुहिण ब्रह्मा द्रुहिण गिरीश सुरपति परिगणित ललित गुणगण। हृदि रमण परम धन त्रिभुवन कमन शमन जगदघवन दहन गहन जनि मृतिवन विदलन। जय जय करुण हृदय भव भयमपनय नय निपुण कुमति श्रुति विचलन। इतोऽनन्तरं सवय्या छन्दसि हिंदी छन्दः वर्तते। सवय्या छन्दसि किमपि वर्तते कविता कीदृशी स्यात् इति इत्यभिलक्ष्य। सुगमत्वमुदञ्चति नोच्च नगो सुगमत्वमुदञ्चति नोच्च नगो निकटे नवला नगरीय दिनो। सुगमत्वमुदञ्चति नोच्च नगो कश्चन उच्च नगः तादृशः सुगमः न भवति यदि तस्य अधस्तात् तस्य उपत्यकायां काचन नगरी मनोहारिणी न स्यात्। सुगमत्वमुदञ्चति नोच्च नगो निकटे नवला नगरीय दिनो। श्रयते भयमेव सुमञ्जुतटं श्रयते भयमेव सुमञ्जुतटं तटिनी तरणाय तरीय दिनो। श्रयते भयमेव सुमञ्जुतटं तटिनी तरणाय तरीय दिनो। विधुरं विधुरम्य मुखं प्रमुखं विधुरं विधुरम्य मुखं प्रमुखं शुचिवागमृतांशु झरीय दिनो। विधुरं विधुरम्य मुखं प्रमुखं शुचिवागमृतांशु झरीय दिनो। वितथा च तथा जनबोध कथा वितथा च तथा जनबोध कथा कविता कवितापहरीय दिनो। वितथा च तथा जनबोध कथा कविता कवितापहरीय दिनो। कवितया उपदेशः प्राप्यते किन्तु कवितायाः मुख्यं हार्दं वर्तते कवितापहरणम् अर्थात् स्वान्तः सुखमवाप्ति स्वान्तः सुखस्य अवाप्तिरेव कवितायाः हार्दं वर्तते इति कृत्वा लिखितं मया। वितथा च तथा जनबोधकथा कविता कवितापहरीय दिनो। विधुरं विधुरम्य मुखं प्रमुखं शुचिवागमृतांशु झरीय दिनो। वितथा च तथा जनबोधकथा कविता कवितापहरीय दिनो। अतः परम् एकं गीतं श्रावयितुमिच्छामि यदि समयः स्यात्। मनो विस्मरति नो ग्रामम्। अस्ति समयः वर्तते न वा? अतिकालः मा स्यात्। वयं पूर्वम् उज्जयिन्याम् आसम् तर्हि समयस्य अवधानं मयि वर्तते। तर्हि एकं गीतं श्रावयामि। सञ्चालकमहोदयेन दत्ता अनुमति। मनो विस्मरति नो ग्रामम्। अस्माकं राष्ट्रं ग्रामप्रधानं राष्ट्रं वर्तते
अस्मद्ग्रामेषु भारतीया यादृशी इदानीन्तने कालेपि वर्तते, तादृशी कदाचन अन्यत्र नास्ति इत्यभिलक्ष्य मया गीतमिदं पूर्वं रचितमासीत्। अधुना श्रावयामि। मनो विस्मरति नो ग्रामम्। इदानीं यद्यपि मनः नगरनिवासी जातः, नागरिकः जातः, तथापि मनः कीदृशः मनः ग्रामं स्मरति इत्यस्ति कथ्यम्। कषायित धूम डंबर साहचर्याभ्यास संयुक्तं परिष्वक्तं नवीनोद्भावनाभि राग निर्मुक्तं। कषायित धूम डंबर साहचर्याभ्यास संयुक्तं परिष्वक्तं नवीनोद्भावनाभि राग निर्मुक्तं। मतेषु प्रत्यहं नवतां दधानं ज्ञान संबुद्धं। मुदा वातानुकूलित कक्ष संचारैक संरुद्धम्। अत्र विपरीत लक्षणया मनसः विशेषणानि दत्तानि। मुदा वातानुकूलित कक्ष संचारैक संरुद्धं। प्रगतिवर्त्मनि समनुयातं मनो विस्मरति नो ग्रामं। निकामं नागरं जातं मनो विस्मरति नो ग्रामं। निकामं नागरं जातं मनो विस्मरति नो ग्रामं। ग्रामः कीदृशः आसीत् बाल्यकाले। अहो ग्रामः सदायो मृन्मयोऽपि हिरण्मयोऽस्माकम्। अहो ग्रामः सदायो मृन्मयोऽपि हिरण्मयोऽस्माकं। यदासीत् बाललीलालोल हिन्दोलाश्रयोऽस्माकं। यदासीत् बाललीलालोल हिन्दोलाश्रयोऽस्माकं। यदीये मञ्जुलोपवने जले शतधा कृता क्रीडा। यदीयक्रोडमापन्ने न संकोचो न वा व्रीडा। यदीये मञ्जुलोपवने जले शतधा कृता क्रीडा। यदीयक्रोडमापन्ने न संकोचो न वा व्रीडा। सदा तं कान्तमवदातं मनो विस्मरति नो ग्रामं। निकामं नागरं जातं मनो विस्मरति नो ग्रामं। प्रगतिवर्त्मनि समनुयातं मनो विस्मरति नो ग्रामं। को वा दधिमन्थनं गोदोहनं हम्बारवोपेतं। शिशूनां रोदनं हसनं वचः कलना स्वभिप्रेतं। कृषीवलवल्लभानां कल्यवर्तविधानकं रम्यं। श्रमिकजनता तते कार्यस्थलेष्वभियानमुद्गम्यं। सुरभिभरमदिरमधुवातं मनो विस्मरति नो ग्रामं। निकामं नागरं जातं मनो विस्मरति नो ग्रामं। प्रगतिवर्त्मनि समनुयातं मनो विस्मरति नो ग्रामं। हरित शाकान्न पूरित शाद्वलांचित भूमि भागास्ते। हरित शाकान्न पूरित शाद्वलांचित भूमि भागास्ते। द्रुमोन्नद्धा गिरिप्रस्तारवन्तो दिग्विभागास्ते। द्रुमोन्नद्धा गिरिप्रस्तारवन्तो दिग्विभागास्ते। कुटिलपथगामिनी स्रोतो वहा सा शोभनाम्राली। तृणाच्छन्ना सुवीथि मध्यकूपो दभ्ररसशाली। प्राचीने समये तत्र ग्रामस्य मध्ये कश्चन गभीरः कूपो भवति स्म। तमभिलक्ष्य उक्तं कुटिलपथगामिनी स्रोतो वहा। ग्रामस्य तत्र बहिर्भागे
कुटिलपथगामिनी स्रोतो वः सा शोभनाम्राली तृणाच्छन्ना सुवीथि मध्यकूपोदभ्ररसशाली कुटजकुसुमैरनाग्रातं मनो विस्मरति नो ग्रामं निकामं नागरं जातं मनो विस्मरति नो ग्रामं निकामं नागरं जातं वसन्ते यत्र सौवर्णी प्रभा रञ्जयति दिग्भागं वसन्ते यत्र सौवर्णी प्रभा रञ्जयति दिग्भागं ज्वलन्नुग्रो निदाघाग्निस्तथा विजहाति नो रागं रसस्निग्धैर्घनैः सह सान्द्रतामुपयाति लोकरुचिः रसस्निग्धैर्घनैः सह सान्द्रतामुपयाति लोकरुचिः शरदि हिमशिशिरयोर्विविधोत्सवैः प्रतिभाति लोकरुचिः शरदि हिमशिशिरयोर्विविधोत्सवैः प्रतिभाति लोकरुचिः प्रकृतिकृतिभिः समाम्नातं मनो विस्मरति नो ग्रामं निकामं नागरं जातं मनो विस्मरति नो ग्रामं प्रगतिवर्त्मनि समनुयातं मनो विस्मरति नो ग्रामं। अन्तिमं वर्तते सरलमनसः सखायो यत्र निर्व्याजात्मसम्बन्धः सरलमनसः सखायो यत्र निर्व्याजात्मसम्बन्धः न कार्पण्यं न नागपि नैव कल्पितसभ्यता बन्धः सरलमनसः सखायो यत्र निर्व्याजात्मसम्बन्धः न कार्पण्यं न नागपि नैव कल्पितसभ्यता बन्धः समे सुख दुःखयो सहभाग संपृक्ता जना नित्यं समे सुख दुःखयो सहभाग संपृक्ता जना नित्यं विभिन्ने जीवनेऽपि विलोक्यते किल यत्र सौहित्यं विभिन्ने जीवनेऽपि विलोक्यते किल यत्र सौहित्यं सुजनतामृतरसस्नातं मनो विस्मरति नो ग्रामं सुजनतामृतरसस्नातं मनो विस्मरति नो ग्रामं निकामं नागरं जातं मनो विस्मरति नो ग्रामं प्रगतिवर्त्मनि समनुयातं मनो विस्मरति नो ग्रामं निकामं नागरं जातं मनो विस्मरति नो ग्रामं। सर्वेभ्यः नमस्कारः। अतीव सुंदरम श्रीमद्भिः गुरुभिः काव्यं पठितमत्र ग्रामो मया स्मर्यते इति कदाचित् प्रतीतिः अत्र भवति। मनः ग्रामं न विस्मरति। ग्रामीणाः किञ्च ग्राम्यकूपाः सरोवराः क्रीडनं या काचिदपि संस्मृतिः सा अत्र काव्ये अध्याये स्थापिता सत्यमेव। प्रगतिवादे इदानीम् आगताः वयं सर्वमपि विस्मरामः। उत्तरप्रदेशसंस्कृतसंस्थानद्वारा समायोजिते संस्कृतसप्ताहान्तर्गते अस्मिन् कविसम्मेलने भवताम् आध्यक्ष्यम् अस्माभिः प्राप्तं। भवतां काव्यपाठेन किञ्च उद्बोधनेन उपकृताः। इदानीम् अस्माकं सर्वेपि यथा अस्माकम् आचार्याः वाचस्पतिमहोदयाः अपि जगदानन्दझा महोदयाः अपि किञ्च दूरदूरात् अपि अनेके श्रोतारः यथा धन्यवादावसरे जगदानन्दझा महोदयाः भविष्यन्त्येव कथिताः सन्ति। तेषां सर्वेषाम् अपि कृते धन्यवादज्ञापनम् आदरणीयाः जगदानन्दझा महोदयाः कुर्वन्ति। भूमा वै सुखम अस्मिन् कविसमवाये सम्पस्थिताः सर्वे प्रणम्याः कवयः उत्तरप्रदेश संस्कृत संस्थानतः सादरं हार्दं ज्ञापयामि।
उत्तर प्रदेश संस्कृत संस्थानस्य मान्याः अध्यक्षवर्याः अस्माकं निदेशकवर्याः श्री पवन कुमार महोदयाः अथ च अध्यक्षवर्याः श्री डॉक्टर वाचस्पति मिश्र महाभागाः अत्र राजन्ते। एतत् दायित्वं मह्यं समर्पितं तेभ्यः हार्दं धन्यवादं ज्ञापयामि। अस्मिन् काव्यसदसि ये कवयः सन्ति ततोतिरिच्य अन्ये अपि सुकवयः अत्र विराजन्ते, तेषां नाम अहं प्रथमं ग्रहीष्यामि। अत्र सन्ति आचार्य रहस्बिहारी द्विवेदी महाभागाः, प्रोफेसर ओम प्रकाश पांडे महाभागाः, डॉक्टर नवलता महोदया, डॉक्टर अवनीन्द्र पांडे महाभागाः। तेभ्यः उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं धन्यवादं सार्थक्यं च बिभर्मि। अस्मिन् कविसमवाये उपस्थिताः कविसम्मेलनस्य अध्यक्षं निर्वहन्तः प्रोफेसर विन्ध्येश्वरी प्रसाद मिश्र महाभागाः, एते मम गुरुकल्पाः गुरुवर्याः, तेभ्यः सार्थक्यं बिभर्मि धन्यवाद ज्ञापनं कर्तुम् अहं समर्थः नास्मि। अन्ये अत्र उपस्थिताः डॉक्टर शशिकान्त तिवारी महोदयाः हरियाणातः, पूर्वम् एते वाराणस्याम् आसन्, सम्प्रति हरियाणां प्रति प्रस्थितः तत्रत्यः जातः डॉक्टर शशिकान्त तिवारी। डॉक्टर वेदव्रतः हरिद्वारतः, डॉक्टर परमानंद झा महोदयः दिल्लीतः, डॉक्टर रेखा शुक्ला महोदया लखनऊतः, डॉक्टर रामकृष्ण तेजस्तायः एर्नाकुलमतः, श्री लोकेशः सम्प्रति लखनऊ नगरे राजते, डॉक्टर मधुसूदन सेना रामटेकतः। एतेषां समेषां कृते हार्दिकं धन्यवादं ज्ञापयामि। अधिकं किं वच्मि, अस्माकं गुरुवर्याः प्रोफेसर विन्ध्येश्वरी प्रसाद महाभागाः, विन्ध्येश्वरी प्रसाद मिश्र महाभागाः, ते कथं किम् एतत् सर्वं तत्र कथितं, काव्ये कति गुणाः आसन्, किं ते उक्तवन्तः इति सर्वं सुजातमेव। केवलं धन्यवादज्ञापननिमित्तम् अहम् अत्र उपस्थितः अस्मि। अतः उत्तरप्रदेश संस्कृत संस्थानतः पुनः पुनः धन्यवादं ज्ञापयामि। आशासे यत् अग्रिमे दिवसे अपि एका कविगोष्ठी आयोजिता भविष्यति, तत्र अपि एते समुपस्थिताः भविष्यन्ति। सादरं प्रार्थये च सर्वे अस्मिन् जूम् लिङ्क् यत् अस्ति तत्र आगच्छेयुः। अस्मान् कृते एतत् साहाय्यं भविष्यति, उत्साहवर्धनं भविष्यति। एतत् उक्त्वा विरमामि। नमो वाः। धन्यवाद।